नारायणं पद्मभवं वसिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं शुकं गौडपदं महन्तं गोविन्द योगीन्द्रमथ शिष्यम्। श्रीशङ्कराचार्यमथस्य पद्म पादं च हस्तमालकं च शिष्यं तं त्रोटकं वार्तिककारमन्यान् अस्मद् गुरुसन्तत्मान्तोऽस्मि। श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भगवन्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवबादरायणं सूतभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। यद्वारे निखिलान्निलिम्पि परिषत् सिद्धिं विदिते निशां श्रीमच्छ्रीलसितं जगद्गुरुपदं नत्वात्मतृप्तिं गतः। लोकाज्ञानपायोदपाटं दूरं श्रीशङ्करं जर्मदं ब्रह्मानन्दसरस्वतीं गुरुवरं ध्यायामि ज्योतिर्मयम्। आवाहनं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। आसनं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। स्नानं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। वस्त्रं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। चन्दनं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। अक्षतं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। पुष्पं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। धूपं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। दीपं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। आत्मनीयं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। नैवेद्यं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। आत्मनीयं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। ताम्बूलं।